शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। गजाननं भूतगणाधिसेवितं कपिध्वम्बुफलचारुभक्षणम् उमासुतं शोकविनाशकारकम् नमामि विघ्नेश्वर पादपङ्कजम्। सजयति सिन्धूरवदनो देवो यत्पादपङ्कजस्मरणम् वासरमणिरिन तमसां राशीन्नाशयति विघ्ननाम्। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः। धूमकेतुर्गणाध्यक्षो फालचन्द्रो गजाननः वक्रतुण्ड शूर्पकर्णो हेरम्बः स्कन्दपूर्वजः। षोडशैतानि नामानि यः पठेच्चनुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटै चैव विघ्नस्तस्य न जायते। विघ्नध्वान्ता निवारणैक तारणिर्विघ्नाटवीह्यववा। द्विघ्नव्यालकुलस्य मत्तगरुडो विघ्नेव पञ्चाननः। विघ्ने तुंगा गिरिप्रभेदना सविर्विघ्नाब्धिकुम्भोद्भवो। विघ्नाघौग घनप्रचण्ड पवनो विघ्नेश्वरः पातु माम्। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। गजाननं भूतगणाधिसेवितं कपिध्वम्बुफलचारुभक्षणम् उमासुतं शोकविनाशकारकम् नमामि विघ्नेश्वर पादपङ्कजम्। सजयति सिन्धूरवदनो देवो यत्पादपङ्कजस्मरणम् वासरमणिरिन तमसां राशीन्नाशयति विघ्ननाम्। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः
लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूमकेतुर्गणाध्यक्षो फालचन्द्रो गजाननः वक्रतुण्ड शूर्पकर्णो हेरम्बः स्कन्दपूर्वजः षोडशैतानि नामानि यः पठेच्चनुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटै चैव विघ्नस्तस्य न जायते विघ्नध्वान्ता निवारणैक तरणिर्विघ्नाटवीह्यववा द्विघ्नव्यालकुलस्य मत्तगरुडो विघ्नेव पञ्चाननः विघ्ने तुंगा गिरिप्रभेदना सविर्विघ्नाब्धिकुम्भोद्भवो विघ्नाघौग घनप्रचण्ड पवनो विघ्नेश्वरः पातु माम्। इति श्रीगणपतिवन्दनम्। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्राधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं ह्रूं ऐरों ह्रूं ह्रः हेरम्बाय नमो नमः। स्वसिद्धिप्रदोषित्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्यं हाय सततं मोदकप्रिय सिन्धूरारुणवश्च पूजितो वरदायकः ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्राधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं ह्रूं ऐरों ह्रूं ह्रः हेरम्बाय नमो नमः। स्वसिद्धिप्रदोषित्वं सिद्धिबुद्धिप्रदो भव
चिन्तितार्थप्रदत्यं हाय सततं मोदकप्रिया सिन्धूरारुणवश्च पूजितो वरदायक ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्राधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं ह्रूं ऐरों ह्रूं ह्रः हेरम्बाय नमो नमः। स्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदत्यं हाय सततं मोदकप्रिया सिन्धूरारुणवश्च पूजितो वरदायक इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्यं देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव त्रामिहां कृपया देव शरणागतवत्सला। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव त्रामिहां कृपया देव शरणागतवत्सला। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे।
पापोऽहं पापकर्माणां पापात्मा पापसंभव त्रामिहां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसंभव त्रामिहां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसंभव त्रामिहां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसंभव त्रामिहां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसंभव त्रामिहां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति
प्रदक्षिण पदे पदे पापोऽहं पापकर्माणां पापात्मा पापसंभव त्रामिहां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः देवस्य त्वा सवितुः पशवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे पापोऽहं पापकर्माणां पापात्मा पापसंभव त्रामिहां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः देवस्य त्वा सवितुः पशवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे पापोऽहं पापकर्माणां पापात्मा पापसंभव त्रामिहां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः देवस्य त्वा सवितुः पशवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे पापोऽहं पापकर्माणां पापात्मा पापसंभव त्रामिहां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे
वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः।
ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं
गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्।
गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्